ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोऽरुणम् उपैगम्य भविद्राम मगस्यो भगवान् ऋषिः। अगस्त्य उवाच राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन्वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभिस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्धप्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुरग्निप्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभिस्तिमान् सुवर्णसदृशो भानु स्वर्णरेता दिवाकरः हरिद्रस्वसहस्रार्चि सप्तसप्तिर्मरीचिमान् तिमिरो मन्मदशम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भशिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनादस्तमो भेदी ऋग्यजुस्सामपारगः घनवृष्टिरपामित्रो विञ्जवीधिप्लवं गमः आतपीमण्डली मृत्युः पिङ्गळः सर्वतापनः रविर्विश्वो महातेजो रक्तसर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे। नाशयत्येष वैभूतं तदैव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्चाक्रतवस्यैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वयेषु रविप्रभुः येन मापस्सु कृत्येषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कच्चिन्न वसीदति राघवः। पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एवमुक्ता तदागस्त्यो जगाम च यदागतं। ये च श्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवप्रियतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षम् अवाप्तवान्। तिराचम्य शुचिर्भूत्वा धनुराधाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधेतस्य धृतोऽभवत्। अधरवीरवद निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्टमानं। निशिचरप्रतिसंशयं विदित्वा सुरगणमज्जगतो वचस्वरेति। आदित्य हृदयं सम्पूर्णम्।